ओम श्री परमात्मने नमः। गीताभ्यासे 14-19 नान्यं गुणेभ्यः कर्तारं नान्यं कर्तारं यदा द्रष्टानुपश्यति पदच्छेदे न अन्यं गुणेभ्यः कर्तारं यदा द्रष्टा अनुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति पदच्छेदे गुणेभ्यः च परं वेत्ति मद्भावं सः अधिगच्छति। वाक्यांशशः विश्लेषणम्। I have the columns here. अनुक्रमाङ्कः कर्तृपदीयः, कर्मपदीयः, अन्ये सुबन्ताः, विधेयाः, अव्ययानि, कृदन्ताः, तिङन्ताः। द्रष्टा अन्यं कर्तारं गुणेभ्यः यदा न अनुपश्यति परं गुणेभ्यः च वेत्ति सः मद्भावम् अधिगच्छति। अन्वेषः शब्दाभ्यासः। यदा द्रष्टा गुणेभ्यः अन्यं कर्तारं न अनुपश्यति यदा अव्ययं वेन् द्रष्टा द्रष्टृ सीयर् विशेषणम् अत्र पुल्लिङ्गं प्रथमा एकवचनं गुणेभ्यः गुण क्वालिटी क्वालिटेटिव्नेस् पुल्लिङ्गं पंचमी बहुवचनम् अन्यम् अन्यत् अदर् सार्वनामिकं विशेषणम् अत्र पुल्लिङ्गं द्वितीया एकवचनं कर्तारं कर्तृ डूअर् विशेषणम् अत्र पुल्लिङ्गं द्वितीया एकवचनं न अव्ययं नो नॉट अनुपश्यति अनुदृश् धातोः लटि प्रथमपुरुषः एकवचनम् अनुदृश् प्रथमगणीयः परस्मैपदी टू सर्वे बिहोल्ड टू कीप इन व्यू टू कीप इन माइंड सी इन प्रोस्पेक्ट गुणेभ्यः परं च वेत्ति परं पर सुप्रीम विशेषणम् अत्र पुल्लिङ्गं द्वितीया एकवचनं च अव्ययम् एंड वेत्ति विद् धातोः लटि प्रथमपुरुषः एकवचनं विद् विदं ज्ञाने टू अंडरस्टैंड टू लर्न टू नो टू रियलाइज एट्सेट्रा अदादिः द्वितीयगणीयः परस्मैपदी सकर्मकः सेट् सः मद्भावम् अधिगच्छति सः तत् सर्वनाम अत्र पुल्लिङ्गं प्रथमा एकवचनं मद्भावं मद्भाव पुल्लिङ्गं द्वितीया एकवचनम् अधिगच्छति अधिगम धातोः लटि प्रथमपुरुषः एकवचनम् अधिगम प्रथमगणीयः परस्मैपदी वन ए टू एक्वायर ऑब्टेन गेट अटेन सेक्यूर आज्ञाकरत्वम् अधिगम्य maybe this is in वेणी संवाद अधिगच्छति महिमानं चंद्रोऽपि निशा परिगृहीतः भर्तारम् अधिगच्छेत् to find to meet with fall in with to see to discover to accomplish अन्वयार्थ ओवरऑल मीनिंग यदा द्रष्टा गुणेभ्यः अन्यं कर्तारं न अनुपश्यति when the perceiver the self finds no agent other than the strands the qualities qualitativeness गुणेभ्यः परं च वेत्ति and realizes that which is beyond the strands qualities qualitativeness सः मद्भावम् अधिगच्छति then he attains my state छंदो विश्लेषण नान्यं गुणेभ्यः कर्तारम् अष्टक्षणी भ्यः कर्ता एतेषां मात्राः द्वे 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 यदा द्रष्टानुपश्यति अष्टक्षाणि नुपश्य एतेषां मात्राः एका द्वे एका गुणेभ्यश्च परं वेत्ति अष्टक्षाणि परं वे एतेषां मात्राः एका द्वे द्वे मद्भावं सोऽधिगच्छति अष्टक्षाणि धिगच्छ एतेषां मात्राः एका द्वे एका प्रथमे पादे अपवादः अन्यथा अस्मिन् चतुर्दशाध्याये 19तमे श्लोके अनुष्टुप् छन्दः स्वाध्यायः नोट्स ऑफ सेल्फ स्टडी
गुणेभ्यः अन्यः कर्ता न seems to be exactly what William Shakespeare wanted to emphasize by his famous quote, "All the world is a stage," in the monologue by the melancholy Jacques in Act 2, Scene 7 of the pastoral comedy As You Like It. To realize and acknowledge Gunebhyaha Anyaha Karta Na includes having clarity that Yaha Pashyati Tathatmanam Akartaram Sapashyati. 13-30. One who sees is the one who sees himself as not the doer. Comes to mind a Marathi song, पाण्या तुझा रंग कसा ज्याला जसा हवा तसा. O water, what color is yours? You obtain to all colors of their choice. Gunaha are like the colors which color the water, which by itself is basically colorless. To attain Madbhavam, it is not only essential to realize and acknowledge Gunebhyaha Anyaha Karta Na, but to think further beyond the strands, qualities, qualitativeness, Gunebhyaha Param Chaveti. The one who is Gunebhyaha Paraha is he. So implicit in Gunebhyaha Param Veti is Gunebhyaha Param Mam Veti. The text can be read and downloaded from my blog post, to which links are given in the description box. Shubhamastu.